आसत्येन रजसा वर्तमानो निवेशयन् अमृतं मर्त्यं च हिरण्ययेन सवितारथेन देवो याति भुवना विपश्यन् उद्वयम् तमसस्परि पश्यन्तो ज्योतिरुत्तरम् देवं देवत्रा सूर्यमगन्मा ज्योतिरुत्तमम् उदुत्यम् जातवेदसम् देवं वहन्ति केतवः दृशे विश्वाय सूर्यम् चित्रम् देवानाम् उदगादनीकम् चक्षुर्मित्रस्य वरुणस्याग्नेः आप्राद्या वा पृथिवी अंतरिक्षगम् सूर्य आत्मा जगतः तस्थुषश्च तच्चक्षुः देवहितम् पुरस्तात् शुक्रमुच्चरतु पश्येम शरदशतम् जीवेम शरदशतम् नन्दाम शरदशतम् मोदाम शरदशतम् भवाम शरदशतम् शृणवाम शरदशतम् प्रब्रवाम शरदशतम् अजीतास्याम शरदशतम् ज्योक्च सूर्यं दृशे य उदगात् महतोर्नवात् विभ्राजमानः शरीरस्य मध्यात् समावृषभः लोहिताक्षः सूर्यो विपश्चिन् मनसा पुनातु